नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द अत श्रीमन्नारायणीये अष्टादशदशकं पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिः सुतः स वेननामा यद्दोषव्यतितमतिः स राजवर्यः त्वत्पादेनिहितमनावनं गतोभूत् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिः सुतः स वेननामा यद्दोषव्यतितमतिः स राजवर्यः त्वत्पादेनहितमनावनं गतोभूत् वेनह वेनः पौराध्यैरुपनिहितकटोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरोत्सीत् सम्प्राप्ते हितकतनायतापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्धावचनपरो मुनीश्वरैस्तैः शापाग्नौ शुलभदशाम शलभदशामनायिवे नहा तन्नाशात्कलजनभीरुखैर्मुनीन्द्रैः तन्मात्राचिरपरिरक्षिते तदङ्गे त्यक्तागे परिमतिता दतोर्दण्डात् दोर्दण्डे परिमतिते त्वमाविरासीः विख्यातप्रतुरिति तापसोपदिष्टैः सूताद्यैपरिणुतभावि भूरि वीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा स भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभित नूमधूदुहस्त्वम् आत्मानं यजति मखैस्त्वयित्रिधामन् आरब्धे शततमवाजिमेधयागे स्वर्धालुशतमक एत्य नीचवेषो देवेन्द्रं मुहुरुतिवाजिनं हरन्तं वह्नौ मुनिवरमण्डले जुहूषौ वृन्दाने कमलभवे क्रतो समाप्तौ साक्षात्त्वं स्वयं स्वं तद्धत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिवहं हितानिशंसन् ऐक्षिष्टाः सनकमुखान्मुनीन् पुरस्तात् विज्ञानं सनकमुकोदितं दधानः स्वात्मानं स्वयमघमो वनान्तसेवि तत्तादृक् पृथुवपुरीषसत्परं मे रोघौघं प्रशमयवातगेहवासिन् विज्ञानं सनकमुकोदितं दधानः स्वात्मानं स्वयमघमो वनान्तसेवि तत्तादृक् पृथुवपुरीष सत्वरं मे रोघौघं प्रशमय वातगेहवासिन् यदि श्रीमन्नारायणीये अष्टादशदशकं समाप्तं सर्वत्र गोविन्दनो नारायणाखिलगुरो भगवन् नमस्ते सर्वत्र गोविन्दनामसंकीर्तनं गोविन्दा गोविन्दा